श्रीरुद्राध्याय प्रश्न महामन्त्रस्य अघोर ऋषिः अनुष्टुप् छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता नमः शिवायेति बीजम् शिवतरायेति शक्तिः महादेवायेति कीलकम्। श्री साम्ब सदाशिव प्रसाद सिद्ध्यर्थे जपे विनियोगः। ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः। दर्शपूर्णमासात्मने तर्जनीभ्याम् नमः। चातुर्मास्यात्मने मध्यमाभ्याम् नमः। निरूढपशुबन्धात्मने अनामिकाभ्याम् नमः। ज्योतिष्ठोमात्मने।